कृषिगौरक्ष्यवाणिज्यम् वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। कृषि गौरक्ष्य वाणिज्यं वैश्य कर्म स्वभावजम्। परिचार्या आत्मकं कर्म शूद्रस्य अपि स्वभावजम्। कृषिगौरक्ष्यवाणिज्यम् कृषिगौरक्ष्यवाणिज्यम् वैश्यकर्म स्वभावजम् वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् शूद्रस्यापि स्वभावजम्। कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम् कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्।